जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र परब्रह्मणे नमः। सर्गः 16 श्लोका नंबर 1। अथ षोडशः सर्गः। प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरोऽभवत्। समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनूमान् विललापः। मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता हि दुःखार्ता कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे। तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसि ते क्षणा। तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत्। अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः। विराधश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः। 14 सहस्राणि रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः। हरश्च निहतः संख्ये ऋषिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मना। ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकविश्रुतः। सागरश्च मया क्रान्तः श्रीमान्नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता। यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः। राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम्। इयं सा धर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तृदृढव्रता। उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः। विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी। धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या राक्षसी वशमागता। सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा कष्टानि प्रविष्टा निर्जनं वनम्। सन्तुष्टा फलमूलेन भर्तृशुश्रूषणा परा या परां भजते प्रीतिं वनेऽपि भवने यथा। सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनामेतामनर्थानामभागिनी।
इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः। रावणेन प्रमथितां प्रपामिव पिपासितः। अस्यानूनं पुनर्लाभाद् राघवः प्रीतिमेष्यति। राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनीं। कामभोगैः परित्यक्ता हीना बन्धुजनेन च। धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी। नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान्। एकस्थहृदया नूनं राममेवानुपश्यति। भर्ता नाम परं नार्याः शोभनं भूषणादपि। येषा हि रहिता तेन शोभनार्हा न शोभते। दुष्करं कुरुते रामो हीनो यदनया प्रभुः। धारयत्यात्मनो देहं न दुःखेनावसीदति। इमामसितकेशान्तां शतपत्रनिभेक्षणां सुखार्हां दुःखितां ज्ञात्वा ममापि व्यथितं मनः। क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्यां। सा राक्षसीभिर्विकृतेक्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले। हिमहतनलिनीव नष्टशोभा व्यसनपरम्परया निपीड्यमाना। सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना। अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः। हिमव्यपायेन च शीतरश्मिः अभ्युत्थितो नैकसहस्ररश्मिः। इत्येवमर्थं कपिरन्ववेक्ष्य सीतेयमित्येव तु जातबुद्धिः। संश्रित्य तस्मिन्निषसादवृक्षे बलिहरीणां वृषभस्तरस्वी। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 16 सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।